ओम श्री परमात्मने नमः। श्री राधा कृष्णाभ्याम नमः। ओम साईनाथाय नमः। श्रीमद् भागवत महापुराण प्रथम खंड सप्तम स्कंद अथ सप्तमोध्याय। प्रहलाद जी द्वारा माता के गर्भ में प्राप्त हुए नारद जी के उपदेश का वर्णन। संस्कृत। नारद उवाच। एवं दैत्यसुते पुष्टो महाभागवतोऽसुर उवाच स्मयमानस्तान् स्मरन् मदनुभाषितं। प्रहलाद उवाच। पितरि प्रस्थिते स्माकं तपसे मंदराचलं युद्धोद्यमं परं चक्रुर्विर्बुधा दानवान् प्रति पिपीलिकैर्हिरेव दिष्ट्या लोकोपतापन पापेन पापो भक्षीति वादिनो वासवादय तेषामतिबलोद्योगं निशम्यासुरयूथपा वध्यमानासुरैर्भीता दुद्रुवुः सर्वतो दिशं कलत्रपुत्रमित्राप्तान् गृहान् पशुपरिच्छदान् नावेक्षमाणास्त्वरिता सर्वे प्राणपरीप्सव व्यलुम्पन् राजशिबिर्ममराजयकाङ्क्षिणः इन्द्रस्तु राजमहिषीं मातरं मम चाग्रहीत् नीयमानां भयोद्विग्नां रुदतीं कुरुरीमिव यदृच्छया गतस्तत्र देवर्षिर्ददृशे पथि प्राहमैनां सुरपते नेतुमर्हस्य नागसम् मुञ्च मुञ्च महाभाग सतीं परपरिग्रहम्। इन्द्रुवाच। आस्ते स्या जठरे वीर्यमविह्यं सुरद्विषः आस्यतां यावत् प्रसवं मोक्ष्येऽर्थपदवीं गतः। नारदवाच। अयं निष्किल्बिषः साक्षान् महाभागवतो महान् त्वया न प्राप्स्यते संस्थामनन्तानुचरो बली इत्युक्तस्तां विहायेन्द्रो देवर्षेर्मानयन्वच अनन्तप्रियभक्तैत्यानां परिक्रम्य दिवं ययौ ततो नो मातरं ऋषिः समानीय निजाश्रमम् आश्वास्ये होष्यतां वत्से यावत्ते भर्तुरागम तथेत्यवात्सीत् देवर्षेरन्ति साप्युकुतो भया यावद्दैत्यपतिर्घोरात् तपसो न न्यवर्तत ऋषिं पर्यचरत्तत्र भक्त्या परमया सती अन्तर्वत्नी स्वगर्भस्य क्षेमायेच्छा प्रसूतये ऋषिकारुणिकस्तस्या प्रादादुभयमीश्वर धर्मस्य तत्त्वं ज्ञानं च मामप्युद्दिश्य निर्मलं तत्तु कालस्य दीर्घत्वात् स्त्रीत्वान् मातुस्तिरोदधे ऋषिणानुगृहीतं मां नाधुनाप्यजहात् स्मृति भवतामपि भूयान्मे यदि श्रद्ध्यतेव च वैशारदी धीश्रद्धातः स्त्रीबालानां च मे यथा जन्माद्या षडिमे भावा दृष्टा देहस्य नात्मना फलानामिव वृक्षस्य कालेनेश्वरमूर्तिना आत्मा नित्यो व्ययः शुद्ध एकः क्षेत्रज्ञ आश्रयः अविक्रियः स्वदृग् हेतुर्व्यापको संज्ञनावृतः एतैर्द्वादशभिर्विद्वानात्मनो लक्षणैः परे अहं ममेत्य सद्भावं देहादौ मोहजं त्यजेत् स्वर्णं यथा ग्रावसुहेमकारः क्षेत्रेषु योगैस्तदभिज्ञ आप्नुयात् क्षेत्रेषु देहेषु तथात्मयोगैरध्यात्मविद् ब्रह्मागतिं लभेत् अष्टौ प्रकृतय प्रोक्तास्त्रय एव हि तद्गुणा विकाराः षोडशाचार्यै पुमानेक समन्वयात् देहस्तु सर्वसंघातो जगत्तस्थुरति द्विधा अत्रैवं मृग्यः पुरुषो नेति नेतीत्यतत्यजन् अन्वयव्यतिरेकेण विवेकेनोशतात्मना
सर्गस्थानसमाम्नार्यैर्विमृश्यद्धिरसत्वरै बुद्धेर्जागरणं स्वप्नः सुषुप्तिरपि वृत्तयः तायेनैवानुभूयन्ते सोऽध्यक्षः पुरुषः परः एभिस्त्रिवर्णैः पर्यस्तैर्बुद्धिभेदैः क्रियोद्भवैः स्वरूपमात्मनो बुद्ध्येत् गन्धैर्वायुमिवान्वयात् एतद्वारो हि संसारो गुणकर्मनिबन्धनः अज्ञानमूलोपार्थोऽपि पुंसः स्वप्न इवेश्यते तस्माद् भवद्भिः कर्तव्यं कर्मणां त्रिगुणात्मनां बीजनिर्हरणं योगः प्रवाहो परमो धियः तत्रोपायसहस्राणामयं भगवतोदितः यदीश्वरे भगवति यथा यैरञ्जसा रतिः गुरुशुश्रूषया भक्त्या सर्वलब्धार्पणेन च संगेन साधुभक्तानामीश्वराराधनेन च श्रद्धया तत्कथायां च कीर्तनैर्गुणकर्मणां तत्पादाम्बुरहध्यानात् तल्लिङ्गेक्षार्हणादिभिः हरिः सर्वेषु भूतेषु भगवनास्त ईश्वरः इति भूतानि मनसा कामैस्ते साधुमानयेत् एवं निर्जितसंवर्गैः क्रियते भक्तिरीश्वरे वासुदेवे भगवति यया संलभते रतिं निशम्य कर्माणि गुणात् न तुल्यान् वीर्याणि लीलातनुभिः कृतानि यदातिहर्षोत्पुलकाशुगद्गदं प्रोत्कण्ठ उद्गायति रौति नृत्यति यदा ग्रहग्रस्त इव क्वचिद्धसत् या क्रन्दते ध्यायति वन्दते जनं मुहुःश्वसन् वक्ति हरे जगत्पते नारायणेत्यात्ममितिर्गतत्रपः तदा पुमान् मुक्तसमस्तबन्धनस्तद्भावभावानुकृताशयाकृते निर्दग्धबीजानुशयो महीयसा भक्तिप्रयोगेण समेत्य अधोक्षजालं भीमिहाशुभात्मनः शरीरिणः संसृतिचक्रशातनं तद्ब्रह्मनिर्वाणसुखं विदुर्बुधास्ततो भजध्वं हृदये हृदीश्वरं कोटिप्रयासो सुरबालका हरेरुपासने स्वे हृदि छिद्रवत्सतः स्वस्यात्मनः सख्युरशेषदेहिनां सामान्यतः किं विषयोपपादनै रायः कलत्वं पशवः सुतादयो गृहामही कुञ्जरकोशभूतयः सर्वेऽर्थकामाः क्षणभङ्गुरायुषः कुर्वन्ति मर्त्यस्य क्रियप्रियं चला एवं हि लोका क्रतुभिः कृता अमी क्षयैष्णवः सातिशया न निर्मला तस्माद्दृष्टश्रुतदूषणं परं भक्त्यैकैशं भजतात्मलब्धये यदध्यर्थये कर्माणि विद्वन्मान्यसकृन्नर करोत्यतो विपर्यासममोघं विन्दते फलम् सुखाय दुःखमोक्षाय संकल्प इह कर्मिणा सदाप्नोति हया दुःखनिहाया सुखावृत कामान् कामयते काम्यैर्यदर्थमिह पुरुषः स वै देहस्तु पारक्यो भङ्गुरो यात्युपैति च किमु व्यवहितापत्यदारागारधनाधय राज्यं कोशगजामात्य भृत्याप्ता ममतास्पदा किमेतैरात्मनस्तुच्छैः सह देहेन नश्वरैः अनर्थैरर्थसङ्काशैर्नित्यानन्दमहो दधे निरूप्यतामिह स्वार्थः किया देहभृतोऽसुरा
निषेकादिष्वस्थासु क्लिश्यमानस्य कर्मभिः कर्माण्यारभते देहि देहेनात्मानुवर्तिना कर्मभिस्तनुते देहामुभयं त्वविवेकतः तस्मादर्थाश्च कामाश्च धर्माश्च यदपाश्रया भजतानिहयात्मानमनीहं हरिमीश्वरं सर्वेषामपि भूतानां हरिरात्मेश्वरः प्रियः भूतैर्महद्भिः स्वकृते कृतानां जीवसंज्ञितः देवोऽसुरो मनुष्यो वा यक्षो गन्धर्व एव च भजन्मुकुन्दचरणं स्वस्तिमान् स्याद्यथा वयं नालं द्विजत्वं देवत्वमृषित्वं वासुरात्मजा प्रीणनाय मुकुन्दस्य न वृत्तं न बहुज्ञता न दानं न तपोनिज्य न शौचं न व्रतानि च प्रीयते मलया भक्त्या हरिरन्यद्विडम्बनं ततो हरौ भगवती भक्तं कुरुत दानवा आत्मापम्येन सर्वत्र सर्वभूतात्मनीश्वरे दैतेया यक्षरक्षांसि स्त्रियः शूद्रा व्रजौकसः खगा मृगः पापजीवा सन्ति ह्याच्युततां गता एतावानेव लोकेऽस्मिन् पुंसः स्वार्थः परस्मृतः एकान्तभक्तिर्गोविन्दे यत्सर्वत्र तदीक्षणम्।